तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभावे च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं अपत्यं पौत्रप्रभृति गोत्रं सूत्रम्। अपत्यं पौत्रप्रभृति गोत्रम् इति त्रीणि पदानि सन्ति। गोत्रम् इति गोत्रसंज्ञाविधायकम् एतत् सूत्रम्। पौत्रप्रभृति अपत्यम् अपत्यमिति संज्ञिवाचकं पदम्। अपत् अपत्यं पौत्रप्रभृति इति संज्ञावाचकं पदम्। एवञ्च इदं संज्ञासूत्रं भवति। यथा गर्गस्य गोत्रापत्यं गार्ग्यः, एवं रूपेण पूर्वम् उदाहरणानि अस्माभिः अवलोकितानि। इदानीं गोत्रं नाम किं? गोत्रं गोत्रम् इति आगतं, युवा युवा इत्यपि आगतं। तर्हि किं नाम तत्सर्वम् इति इदानीम् एकैकशः उच्यते। गोत्रम् इत्युक्ते अपत्यं पौत्रप्रभृति इत्यर्थः। तत् कथमिति चेत् उच्यते, अपत्यम् अपत्याधिकारात् सिद्धे पुनः अपत्यग्रहणं व्यर्थम् इत्यतः अपत्यत्वेन विवक्षितं पौत्रप्रभृति इति। तत्र अपत्यत्वेन यद्विवक्षितं पौत्रादि अपत्यं वर्तते तद् गोत्रसंज्ञं भवति इति। तत्र बोधयितुं पुनः अपत्यग्रहणम् उक्तम्। तस्यापत्यमिति अधिकारेव अधिकारादेव अपत्यम् इत्यर्थः सिद्ध्यति। पुनः अपत्यग्रहणं किमर्थम् इति चेत् एतादृशम् अर्थं बोधयितुम्। अपत्यत्वेन विवक्षितमिति, अपत्यत्वेन विवक्षितम् इति एतादृशम् अर्थं कथयितुं तत्र पुनः अपत्यग्रहणमुक्तम् इति बालमनोरमायां वर्तते। तत्त्वबोधिन्यां पुनः भिन्नप्रकारेण अस्ति, तदग्रे वदिष्यामि। एवञ्च पौत्रत्वादिना विवक्षितानां पौत्रादीनां न गोत्रसंज्ञा इति भावः। नाम एतादृशार्थकथनेन किं सिद्ध्यति इति चेत्, पौत्रत्वादिना विवक्षितानां पौत्रादीनां गोत्रसंज्ञा न भवति, अपत्यत्वेन विवक्षितानां पौत्रादीनामेव गोत्रसंज्ञा भवेत्। नाम एषः मम पौत्रः इति पौत्रत्वेन अथवा प्रपौत्रत्वेन यः विवक्ष्यते तस्य गोत्रसंज्ञा न भवेत्।
यः प्रपौत्रः अस्ति अथवा पौत्रः अस्ति सः यदि अपत्यत्वेन विवक्ष्यते, अपत्यमित्युक्ते सन्तानं, सन्ततिः इत्यर्थे यदि विवक्ष्यते, तदा एव गोत्रसंज्ञा स्यात्। नाम उदाहरणार्थं गर्गस्य पौत्रः, तर्हि सः गार्ग्यः। गर्गस्य पौत्रः इत्युक्ते गर्गस्य गोत्रापत्यमित्यर्थः। अपत्यत्वेन विवक्षितं, न केवलं पौत्रत्वेन। अतः पौत्रप्रभृति इति उक्तम्। अग्रेपि तत्र सन्ततिर्भवति, केवलं पौत्रप्रपौत्रपर्यन्तमेव नास्ति, अग्रेपि गोत्रमनुवर्तते। अतः पौत्रप्रभृति यदस्ति तृतीयापत्यम् आरभ्य, ततः तत् अपत्यत्वेन विवक्षितं स्यात्। अपत्यत्वं नाम सन्ततित्वेन, सन्तानत्वेन विवक्षितं स्यात्, तदा गोत्रसंज्ञा भवति। यदि पौत्रत्वेन प्रपौत्रत्वेन विवक्ष्यते तदा गोत्रसंज्ञा न स्यात्। अतः अपत्यत्वेन विवक्षितम् इति उच्यते। अपत्यत्वेन विवक्षितं पौत्रप्रभृति, पौत्रमारभ्य गोत्रसंज्ञा भवति इति। सन्ततिर्गोत्रजनन कुलान्यभिजनान्वयौ इति तत्र कोशः अस्ति। सन्ततिर्गोत्रजननकुलान्यभिजनान्वयौ, सन्ततिः गोत्रजननकुलानि अभिजन अन्वयौ, अभिजनः अन्वयः। एवं रूपेण तत्र कुलस्य अ, अर्थः उच्यते। सन्ततिः, गोत्रं, जननं, कुलम्, अभिजनः, अन्वयः, एवं रूपेण एते सर्वेपि कुलवाचकाः, गोत्रवाचकाः, सन्ततिवाचकाः, सन्तानवाचकाः सन्ति। अतः अनेन कोशेन गोत्रशब्दस्य सन्ततिवाचकत्वं ज्ञायते। तस्मात् पुत्रस्यापि गोत्रत्वे प्राप्ते पौत्रादिग्रहणादिह शास्त्रे पुत्रस्य न गोत्रत्वम्। तर्हि कुलं सन्ततिः इति उच्यते चेत् पुत्रः अपि सन्ततिरेव खलु। तर्हि पुत्रस्यापि गोत्रसंज्ञा अस्ति वा इति चेत् सत्यं, पुत्रः यद्यपि सन्ततिरेव, अपत्यमेव, तथापि पौत्रप्रभृति इति उक्तं खलु। पौत्रप्रभृति इति ग्रहणेन अस्मिन् व्याकरणशास्त्रे पुत्रस्य गोत्रसंज्ञा नास्ति, पौत्रप्रभृति एव गोत्रसंज्ञा। तर्हि पुत्रस्य पुत्रः तत्कुले न भवति वा इति चेत् पुत्रः गर्गस्य पुत्रः तावदेव। तत्र गर्गकुलम् इत्युक्ते पौत्रप्रभृति वक्तव्यं, नाम गोत्रत्वेन शास्त्रे। यद्यपि सन्ततिरेव, तथापि पौत्रप्रभृति एव तत्र गोत्रत्वेन गण्यते। नो चेत् पुत्रत्वेनैव तस्य। अतः पुत्रस्यापि गोत्रत्वे प्राप्ते, सन्ततिर्गोत्र इत्यादि कोशेन पुत्रस्यापि गोत्रत्वे प्राप्ते पौत्रप्रभृति इति ग्रहणात् अस्मिन् शास्त्रे पुत्रस्य गोत्रसंज्ञा न भवति, अपि तु पौत्रप्रभृति एव इति अर्थः सिद्ध्यति। पुनः प्रश्नः क्रियते, आत्मजस्तनयः सूनुः सुतः पुत्रस्त्रियान् त्वमी आहुर्दुहितरं सर्वे पत्यं तोकं तयोः समे इति। तत्र अपत्यम्, आत्मजः, तनयः, सूनुः, सुतः, पुत्रः, एवं तोकम्, एतेषां
सर्वेषां तत्र अपत्यार्थः अस्ति। अतः अस्मात् कोशात् अपत्यशब्दस्य पुत्रे एव रूढत्वात्, अपत्यमित्युक्ते मम अपत्यम् इत्युक्ते मम पुत्रः इति तत्र अपत्यशब्दस्य पुत्रार्थे एव व्यवहारे रूढिरस्ति। तर्हि कथम् अपत्यं पौत्रप्रभृति इति उच्यते? पौत्रप्रभृति इति पौत्रशब्दस्य अपत्यशब्दस्य च कथं समानाधिकरण्यं, कथं विशेषणविशेष्यभावः? यतोहि पौत्रः इत्युक्ते तृतीयः भवति, अपत्यम् इत्युक्ते द्वितीयः भवति। तर्हि द्वितीयतृतीययोः सन्तानयोः कथं समानाधिकरण्यं भवति? यतोहि पुत्रशब्द अपत्यशब्दस्य पुत्रेव रूढत्वमस्ति, न तु पौत्रे। तर्हि कथं तत्र पुत्रपौत्रयोः समानाधिकरण्यं कथं भवति इति चेत् मैवम् एवं न वक्तव्यम्। अत्र अपत्यशब्दः यः अस्ति, अपत्यं पौत्रप्रभृति गोत्रमिति सूत्रे, सः न आत्मजपर्यायः, नाम आत्मजस्तनयसूनुः इति पुत्रः इत्यर्थे तत्र अपत्यशब्दस्य प्रयोगः नास्ति। किन्तु पुत्रपौत्रादिसन्ततिपर्यायः, अत्र अपत्यमिति शब्दस्य कः अर्थः इत्युक्ते पुत्रपौत्रादिसन्ततिपर्यायः इत्यर्थः। न पतन्ति नरके पितरः येन तदपत्यम्। न पतन्ति नरके पितरः येन, नाम यस्य कारणेन, यस्य अपत्यस्य कारणेन पितरः नरके न पतन्ति। यतोहि पुत्रः इत्युक्ते पुन्नाम्नः नरकात् त्रायते इति पुत्रः इति उच्यते। तद्वत् अपत्यमिति शब्दस्यापि अपत्यं नाम न पतन्ति पितरः इति। न पतन्ति इति, न पतन्ति येन इति तदपत्यम्। येन नाम यस्य पुत्रस्य कारणेन पितरः नरके न पतन्ति, नाम तत्र पितृयज्ञपरिपालनेन यस्य उत्पत्त्या, पुत्रस्य उत्पत्त्या तद्वंशः अनुवर्तते। अतः तत्र पितॄणां कृते पिण्डप्रदानार्थं सः पुत्रो भवति। तेन कारणेन ते नरके न पतन्ति, तस्मात् तदपत्यम् इति उच्यते इति पङ्क्तिविंशति इत्यादि सूत्रे भाष्ये तथा व्युत्पादितम्। तथा च पौत्रादयः अपि पितामहादीनां नरकात् उद्धर्तारः इति तेषामपि अपत्यमस्त्येव इति एको गोत्रे इति सूत्रभाष्ये स्पष्टम्। नाम इदानीं केवलं तत्र पुत्रः एव, नाम अपत्यमेव नरकात् एतान् त्रायते इति नास्ति। पौत्रादयः अपि पितामहादीनां नरकात् उद्धर्तार एव, नाम पितामहादीनामपि, पितृपितामह पितामह प्रपितामहादीनपि नरकात् उद्धरन्ति पौत्रादयः। यतोहि तत्र श्राद्धादिकं कर्म पौत्रादिभिरपि पितामहादीनां क्रियते, येन पितामहादीनामपि नरकात् उद्धारः कृतो भवति। अतः पौत्रादीनामपि इदानीम् अपत्यत्वेनैव तत्र वक्तुं शक्यते। अतः तेषामपि अपत्यत्वम् अस्त्येव इति एको गोत्रे इति सूत्रभाष्ये स्पष्टम्। एको गोत्रे इति सूत्रभाष्ये एवं तत्र उक्तमस्ति, पौत्रादयः अपि पितामहादीनाम् उद्धर्तारः नरकादिति कृत्वा
तेऽपि अपत्यत्वेन अभिधीयन्ते, पुत्रः अपि अपत्यत्वेन अभिधीयते, परन्तु गोत्रं तावत् पौत्रप्रभृति यदस्ति ततः एव भवति, न तु पुत्रस्य इति तात्पर्यम्। एतच्च महाभारतादौ जरत्कार्वाद्युपाख्यानेषु प्रसिद्धमेव इति, महाभारतादिष्वपि एवं रूपेण पितामहादीनामपि तत्र पौत्रादिभिः कृतः उद्धारः तत्र उपाख्यानादिषु उच्यते इति, तत् प्रसिद्धमेव इति उच्यते। कोशस्तु सूत्रभाष्यादिविरुद्धत्वात् उपेक्ष्य एव आत्मजस्तनयः सूनुः सुतः पुत्रस्त्रियान् त्वमी आहुर्दुहितरं सर्वे पत्यं तोकं तयोः समेति यः अमरः अस्ति, सः अमरकोशस्तु सूत्रभाष्यादिविरुद्धत्वात् अस्मिन् सूत्रे अस्मिन् सन्दर्भे उपेक्ष्य एव। अतः अत्र अपत्यमित्युक्ते पुत्रः इत्यर्थे प्रयोगः नास्ति, भाष्ये तथा नोक्तम्। अतः भाष्यविरुद्धत्वात् अयमर्थः उपेक्ष्यः एव, नाम अपत्यशब्दस्य पुत्रः इत्यर्थः उपेक्ष्य एव। न च एवमपि गर्गस्य पुत्रोऽपि आङ्गिरसः पौत्रत्वात् गोत्रं स्यादिति वाच्यम्। इदानीम् एवमुच्यते चेदपि, नाम इदानीम् अपत्यत्वेन विवक्षितमिति उक्तं, नाम कुलत्वेन अथवा सन्ततित्वेन इति उक्तं, सन्ततित्वेन विवक्षिते। तथा चेदपि इदानीं गर्गस्य पुत्रः अपि अङ्गिरसः पौत्रः भवति। गर्गस्य पुत्रः परन्तु अङ्गिरसः पौत्रः, तर्हि पौत्रत्वात् तत्र गोत्रं स्यात् खलु। ಇದು पौत्रप्रभृति इति उक्तं खलु, अपत्यत्वेन विवक्षितं पौत्रप्रभृति इति उक्तं। तर्हि अत्रापि यः गर्गस्य पुत्रो वर्तते, अङ्गिरसः पौत्रो वर्तते, तस्यापि अङ्गिरसः पौत्रत्वेन विवक्षिते, नाम पौत्रप्रभृति इति कथनात् तस्यापि अङ्गिरसः अपि गोत्रसंज्ञा स्यात्। गर्गस्य पुत्रः अपि अङ्गिरसः पुत्रः, अतः यः गर्गस्य पुत्रः अस्ति, यः अङ्गिरसः पौत्रः अस्ति, तस्यापि गोत्रसंज्ञा स्यात् इति चेत् न च वाच्यम्। यस्य यः पौत्रादिः तस्य तद्गोत्रमिति व्याख्यानादित्यलम्। यस्य यः पौत्रादिः तस्य तद्गोत्रमिति व्याख्यानात्, नाम यस्य पौत्रादिः, इदानीं कश्चित् गर्गः अस्ति, तस्य पुत्रः चेदेव सः पौत्रो भवति। गर्गस्य पुत्रः परन्तु अङ्गिरसः पौत्रः अस्ति चेत् तत् तत् कुलीयः तद्गोत्रीयः न भवति, यतोहि अङ्गिराः इति भिन्नः, गर्गः इति भिन्नः, परन्तु तत्र पुत्रः पुनः स एव तस्य पौत्रः। अङ्गिरसः पौत्रः, परन्तु सः गर्गकुले नागच्छति। गर्गस्य पुत्रः एवं अङ्गिरसः पौत्रः यः अस्ति, सः तत्कुले नागच्छति, अङ्गिरसः कुले नागच्छति। किमर्थम् इत्युक्ते सः गर्गस्य पुत्रो वर्तते, गर्गस्य पौत्रः चेत् भवितुमर्हति, गर्गस्य पौत्रः नास्ति, गर्गस्य पुत्रः परन्तु अङ्गिरसः पौत्रः, पौत्रमस्ति खलु, तर्हि अपत्यत्वेन विवक्षितं पौत्रप्रभृति इति अस्ति खलु, तर्हि किमर्थम् अत्र गोत्रसंज्ञा न भवति इति चेत्, तत्र गर्गस्य पुत्रः गर्गस्य पौत्रः चेदेव यस्य यः पौत्रादिः तस्यैव तद्गोत्रसंज्ञा भवति। अतः अङ्गिरसः पौत्रः चेत् सः गर्गकुले उत्पन्नः इति वक्तुं न शक्यते। अङ्गिरसः पौत्रः चेत् सा अङ्गिरसः महर्षेः गोत्रे उत्पन्नः एव भवति। एवं रूपेण अन्यस्मिन् गोत्रे उत्पन्नः अन्यस्य गोत्रे उत्पन्नश्च परस्परं
तत्र गोत्रसंज्ञां न प्राप्नुतः इति तात्पर्यम्। अतः यस्य यः पौत्रादिः तस्य तत्सेव तद्गोत्रं भवति, न तु अन्यस्य पौत्रत्वेन विवक्षायाम् इति अलम् इति बालमनोरमायाम् एतावदुक्तमस्ति। इदानीं तत्त्वबोधिन्यां किमुक्तम् इति चेत् अपत्यं पौत्र ननु अपत्यग्रहणं व्यर्थं पौत्रादेः अपत्यत्वाव्यभिचारादित इत्यत आह अपत्यग्रहणं व्यर्थम्। अपत्यं पौत्रप्रभृतिगोत्रमिति सूत्रे अपत्यग्रहणं व्यर्थम्। पौत्रादेः अपत्यत्व अव्यभिचारात्, यत् पौत्रादिः तत्र अपत्यमेव भवति खलु। तर्हि पुनः तत्र अपत्यग्रहणं किमर्थं? पौत्रः इत्युक्ते तद् अन्ततो गत्वा अपत्यमेव भवति, सन्तानमेव भवति। पुनः तत्र अपत्यग्रहणं किमर्थम् इति चेत् अपत्यत्वेन विवक्षितमिति। अपत्यत्वेन विवक्षितं, पौत्रादित्वेन न विवक्षितम् इति तत्र एवं रूपेण विवक्षितार्थं कथयितुं तत्र पुनः अपत्यग्रहणम् उक्तम्। विवक्षितमिति किम्? अपत्यत्वेन विवक्षितम् इति किमर्थम्? अपत्य अपत्यार्थे इति वक्तुं शक्यते खलु। इति चेत् वस्तुतः पौत्रप्रभृति एव यदा शेषत्वेन विवक्ष्यते, नाम पौत्रप्रभृति पौत्रमारभ्य यदा शेषत्वेन विवक्ष्यते, तदा गर्गस्य इदं, नाम गर्गस्य पौत्रः, गर्गस्य गोत्रापत्यं नाम पौत्रः इत्यर्थे गर्गस्य इदम् इति तस्येदमिति सूत्रेण तत्र अण् प्रत्ययप्रसङ्गः तद् मा भूत् इति हेतोः विवक्षितम् इति उक्तम्। अपत्यत्वेन विवक्षितम् नाम तत्र इदं त्वेन इदमर्थः अपि अपत्यार्थः इति पूर्वं विचारः कृतः खलु सामान्यरूपेण। इदमर्थ इदमर्थेऽपि अपत्यार्थस्य अन्तर्भावात् इति पूर्वमुक्तमासीत्। तद् तथा तत्र शेषत्वेन विवक्ष्यते इत्युक्ते यदा पौत्रप्रभृति पौत्रादिकं शेषत्वेन विवक्ष्यते, नाम गर्गस्य इदं, गर्गस्य इदम् इत्युक्ते गर्गस्य गोत्रापत्यम् इत्यर्थः। तर्हि तस्मिन् अर्थे गर्गस्य इदमर्थे गोत्रापत्यम् इत्यर्थे प्रत्ययः न स्यात्। नाम गर्गस्य गोत्रापत्यं गर्गस्य इदम् इति द्वयोः एकार्थत्वमादाय अत्र अण् प्रत्ययः न स्यात्। गर्गस्य इदम् इत्यर्थे गोत्रापत्यम् इति अर्थमादाय अण् प्रत्ययः कर्तुं न शक्यः। तस्येदमिति सूत्रेण अण् प्रत्ययः न शक्यः। किमर्थमित्युक्ते अपत्यत्वेन विवक्षितमिति उक्तम्। अत्र तु इदं त्वेन विवक्ष्यते, अतः गर्गस्य इदमित्यर्थे तत्र अण् प्रत्ययः न भवति। अन्ये तु वस्तुतः पौत्रादीनामेव तत्त्वेन विवक्षायां संज्ञा मा भूत्, अपत्यत्वेन विवक्षायामेव यथा स्यात् इत्येवमर्थं तत् अपत्यग्रहणम् इति केचन वदन्ति। किं वदन्ति? पौत्रादीनामेव तत्त्वेन विवक्षायां नाम अपत्यत्वेन विवक्षायां संज्ञा मा भूत्। एतत् पूर्वमपि उक्तं, बालमनोरमायामपि एतदेव उक्तम्। पौत्रादीनामेव अपत्यत्वेन विवक्षायां तत्त्वे पौत्रादीनामेव पौत्रत्वेन विवक्षायां संज्ञा मा भूत्। पौत्रादीनामपि अपत्यत्वेन विवक्षायामेव तत्र प्रत्ययः स्यात्। पौत्रादीनां पौत्रत्वेन विवक्षा चेत् तत्र गोत्रसंज्ञा न भवति। यदि अपत्यग्रहणं न स्यात् तर्हि पौत्रादिकमपि अपत्यमिति कृत्वा तत्र पौत्रादित्वेन विवक्षा अस्ति चेदपि गोत्रसंज्ञा स्यात्। तन्माभूत्। तदर्थम् अपत्यत्वेन विवक्षितं यद् पौत्रप्रभृति वर्तते, पौत्रादिकमस्ति, तस्यैव
गोत्रसंज्ञा स्यात् तदर्थं तत्र अपत्यग्रहणम् इति उक्तं। तेन किं सिद्ध्यति इत्युक्ते तेन औपगवः इत्यादौ अनर्थस्य गोत्रसंज्ञा सिद्ध्यति। तेन नाम यदा पौत्र पौत्रप्रभृति अपत्यत्वेन विवक्ष्यते तो अपत्यत्वेन विवक्षितं यद् पौत्रप्रभृति अस्ति तस्यैव गोत्रसंज्ञा अस्ति इति कथनेन अत्र उपगोः अपत्यं नाम उपगोः गोत्रापत्यम् इति गोत्रापत्यार्थे यः अण् प्रत्ययः क्रियते तस्यापि अण् प्रत्ययान्तस्यापि इदानीं गोत्रसंज्ञा सिद्ध्यति। औपगवः इत्युक्ते उपगोः गोत्रापत्यमित्यर्थः। उपगोः गोत्रापत्यं पुमान् औपगवः उपगोः अनन्तरापत्यम् औपगवः एवं रूपेण तत्र अनन्तरापत्ये यु गोत्रापत्ये च प्रत्ययः भवेत्। उपगोः अपत्यमित्यर्थेपि अण् प्रत्ययो भवति, उपगोः गोत्रापत्यमित्यर्थेपि अण् प्रत्ययो भवति। यतोहि अन्यः विशिष्टः कश्चित् प्रत्ययः नोक्तः। यतो अत इन् इति तु अत्र न प्रवर्तते, यतो उपगु इति उकारान्तशब्दः। अतः यः तस्यापत्यमिति सूत्रेण अण् प्रत्ययः क्रियते सः कस्मिन् अर्थे भवति इति चेत् यदि साक्षात् अपत्यत्वेन विवक्ष्यते अपत्यार्थे भवति। यदि अपत्यत्वेन विवक्षितं पौत्रप्रभृति इति स्वीक्रियते तर्हि पौत्रप्रभृत्यर्थे तत्र अण् प्रत्ययो भवति, परन्तु तदा गोत्रसंज्ञा भवति। यदा अपत्यत्वेन विवक्षितं पौत्रप्रभृति इति भवति नाम उपगोः गोत्रापत्यमिति अर्थः यदा भवति तदा तावत् तत्र अनर्थस्य नाम अण् प्रत्ययान्तस्य शब्दस्य गोत्रसंज्ञा भवति। तदेव उच्यते। न हि अणः पौत्रत्वादिकं शक्यतावच्छेदकं किन्तु अपत्यत्वमेव। तर्हि अण् प्रत्ययस्य कः अर्थः? अण् प्रत्ययस्य पौत्रप्रभृति इत्यर्थो वा नाम पौत्रत्वं पौत्रः इत्यर्थो वा अथवा अपत्यमित्यर्थो वा इति चेत् अणः पौत्रत्वादिकं न शक्यतावच्छेदकं किन्तु अपत्यत्वमेव। नाम उपगोः गोत्रापत्यम् इति यदा विग्रहः क्रियते तदा तु यत् पौत्रत्वादिकमस्ति तत् शक्यतावच्छेदकं न भवति। नाम शक्यार्थत्वेन स्वीकर्तुं न शक्यते। तर्हि शक्यार्थः कः इति चेत् अपत्यमेव। नाम अण् प्रत्ययस्य शक्यार्थः कः शक्यतावच्छेदकं किम् इत्युक्ते अपत्यत्वमेव न तु पौत्रत्वादिकम्। यतोहि पौत्रत्वेन विवक्षायां पौत्रार्थे अण् प्रत्ययः नास्ति। अपत्यत्वेन विवक्षायां तत्र पौत्रादेः गोत्रसंज्ञा विधीयते। अतः तत्र अपत्यत्वेनैव वक्तव्यं न तु पौत्रत्वेन। अतः अण् प्रत्ययस्य पौत्रः इत्यर्थः नास्ति। अण् प्रत्ययस्य अपत्यं गोत्रापत्यम् इत्याद्यर्थः। अतः उपगोः अपत्यम् इत्युक्ते उपगोः पौत्रः इति अत्र वाच्यार्थः नास्ति, शक्यार्थः नास्ति। अत्र उपगोः अपत्यम् इत्युक्ते उपगोः गोत्रापत्यम् इत्यर्थः। अतः अण् प्रत्ययस्य गोत्रापत्यम् इति अर्थः। अतः तत्र पौत्रत्वादिकं शक्यतावच्छेदकं न भवति, अपि तु अपत्यत्वमेव। नाम उपगोः गोत्रापत्यम् उपगोः युवापत्यम् उपगोः अनन्तरापत्यम् एवं रूपेण सर्वत्र अपत्यम् इत्येव प्रत्ययस्य शक्यतावच्छेदकं भवति। पौत्रत्वादिकं तु तत्र शक्यतावच्छेदकं न भवति इत्यर्थः। अणः पौत्रत्वादिकं न शक्यतावच्छेदकं किन्तु अपत्यत्वमेव। अन्यथा गोत्राधिकारस्थयज्ञाद्यर्थस्यैव गोत्रसंज्ञा स्यादिति। अन्यथा
तावत्। अन्यथा गोत्राधिकारस्थ यञाद्यर्थस्यैव गोत्रसंज्ञा स्यात्। नाम यदि अपत्यत्वं शक्यतावच्छेदकं न भवति, नाम केवलं पौत्रत्वमेव, पौत्रप्रभृति एव शक्यतावच्छेदकं स्यात्, पौत्रत्वादिकं यदि शक्यतावच्छेदकं स्यात्, अ, तर्हि तत्र गोत्राधिकारस्थ यजाद्यर्थस्यैव गोत्रसंज्ञा स्यात्। न न तु तस्यापत्यमिति सूत्रेण औपगवः इत्यादौ अनर्थस्य शक्यतावच्छेदकत्वं न स्यात् इति। शक्यतावच्छेदकम् इत्युक्ते शक्यः अर्थः इति तात्पर्यम्। अण्प्रत्ययस्य शक्यार्थः कः इति चेत् अपत्यम् इति। अण्प्रत्ययस्य शक्यार्थः पौत्रः इति न इति तात्पर्यम्। यद्यपि पौत्ररूपार्थः तत्र अस्ति, परन्तु सः पौत्रः एव अपत्यत्वेन विवक्षितः, न तु पौत्रत्वेन। पौत्रत्वेन विवक्षितः चेत् तत्र प्रत्ययो न भवति, सः शक्यतावच्छेदकः अर्थः नास्ति, शक्यार्थः नास्ति, अपि तु पौत्ररूपः अर्थः एव। अतः गर्गस्य गोत्रापत्यम् इति वक्तुं शक्यते। गर्गस्य गोत्रापत्यम् इत्यस्य गर्गस्य अपत्यत्वेन विवक्षितम् इत्यर्थः। अतः गर्गस्य पौत्रः, गर्गस्य गोत्रापत्यं, गर्गस्य अपत्यम्। अपत्यम् इत्युक्ते तत्र किं किं स्वीकर्तुं शक्यते? अनन्तरापत्यं स्वीकर्तुं शक्यते, गोत्रापत्यं स्वीकर्तुं शक्यते, युवापत्यं स्वीकर्तुं शक्यते। अतः अपत्यमिति सर्वत्र समानमस्ति। अतः सर्वसामान्येन यद् यद् विवक्ष्यते तत्तु पौत्रप्रभृति स्यात्, तदा एव गोत्रं भवति। युवसंज्ञा कदा भवति इति अग्रिमसूत्रे उच्यते। अतः अपत्यत्वं शक्यतावच्छेदकम् इति यदि न उच्येत, तर्हि किं भवति? तत्र गोत्रे गोत्राधिकारे यः गर्गादिभ्यो यन् इत्यादि सूत्रमस्ति, तत्र तादृश यणाद्यर्थस्यैव गोत्रसंज्ञा स्यात्, न तु अणाद्यर्थस्य, न तु अण् प्रत्ययार्थस्य। अतः अपत्यं नाम गोत्रापत्यमपि भवितुमर्हति, युवापत्यं भवितुमर्हति, अनन्तरापत्यमपि भवितुमर्हति। यथा तत्र सूत्रैः उक्तं, यदि सूत्रैः विशिष्टार्थः उक्तः, तर्हि तत्र तस्मिन्नेव अर्थे प्रत्ययो भवति। यदि विशिष्टार्थः नोक्तः, तस्यापत्यम् इत्यत्र विशिष्टार्थः कोऽपि नोक्तः, तर्हि तत्र अनन्तरापत्यमपि स्वीकर्तुं शक्यते, गोत्रापत्यमपि स्वीकर्तुं शक्यते, युवापत्यमपि स्वीकर्तुं शक्यते। प्रक्रियायां भेदो भवति। अतः औपगवः इत्यत्र उपगोः गोत्रापत्यम् इत्यर्थेव तत्र इत्यर्थेपि अण् प्रत्ययः वक्तुं शक्यः। अतः अनर्थस्य तत्र गोत्रसंज्ञा भवति, नाम अण् प्रत्ययान्तस्य शब्दस्य गोत्रसंज्ञा भवति, यतोहि उपगोः गोत्रापत्यमस्ति। अतः अत्र अणः शक्यतावच्छेदकत्वं किम् इति चेत् अपत्यत्वमेव, न तु पौत्रत्वम् इति तात्पर्यम्। यदि पौत्रत्वमित्येव स्वीक्रियेत, अपत्यत्वमिति न स्वीक्रियेत, तर्हि गोत्रापत्यम् इत्युक्ते कः अर्थः इति चेत् गोत्रे इत्यधिकारे गर्गादिभ्यो इन् इत्यादिकं यदस्ति, तादृशप्रत्ययान्तस्यैव गोत्रसंज्ञा स्यात्। अपत्यत्वेन विवक्षितं यदस्ति तस्य गोत्रसंज्ञा न स्यात्। तेन औपगवः इत्यादौ अण् प्रत्ययार्थः अण् प्रत्ययस्य गोत्रसंज्ञा, अण् प्रत्ययान्तस्य गोत्रसंज्ञा न स्यात्, तदेव तात्पर्यम्। अवगम्यते? आम् कुत्रापि क्लेशः अस्ति वा? अवगतम्। तात्पर्यम् एतदेव। तत्र अपत्यं नाम अपत्यसामान्यं स्वीकरणीयम्। अपत्यमित्युक्ते तत्र अनन्तरापत्यम् एवं रूपेण न स्वीकरणीयम्, यतोहि तस्यापत्यमिति सामान्यं सूत्रम्। यदि
गोत्रे इति अधिकारे प्रत्ययः विहितः, तस्यैव केवलं गोत्रार्थे प्रत्ययो भवति, गोत्रापत्यमित्यर्थे। यत्र गोत्रे इत्यधिकारे नास्ति तत्र सर्वापत्य प्रत्ययः, गोत्रापत्येपि युवापत्येपि अनन्तरापत्येपि प्रत्ययः भवितुं शक्यते इति तात्पर्यम्। एवम् अनन्तरं ननु अपत्याधिकारे गोत्रयुवसंज्ञाकरणसामर्थ्यात् अपत्यमिति लभ्यते वेति तेनैव उक्तप्रयोजनसिद्धौ किम् अनेन अत्र अपत्यग्रहणेन इति चेत् अत्राहुः इति अस्ति। नाम अपत्याधिकारे गोत्रयुवसंज्ञाकरणसामर्थ्यात्, इदानीं गोत्रसंज्ञा कुत्र कृता इत्युक्ते तस्यापत्यमित्यधिकारे एव कृता। युवसंज्ञा कुत्र कृता, तस्यापत्यमित्यधिकारे, तस्यापत्यमिति कश्चन अधिकारः, तस्मिन् अधिकारे गोत्रसंज्ञापि अस्ति युवसंज्ञापि अस्ति। तर्हि गोत्रयुवसंज्ञाकरणसामर्थ्यात् कुत्र, अपत्याधिकारे, अपत्याधिकारे एव अस्ति इति कारणेन गोत्रयुवसंज्ञयोरपि अपत्यमित्यर्थः सिद्ध्यत्येव। अतः सामर्थ्यात् अपत्यमिति लभ्यते वेति तेनैव उक्तप्रयोजनसिद्धौ, नाम गोत्रयुवसंज्ञकरणयोरेव अपत्याधिकारस्थत्वात् उक्तप्रयोजनसिद्धौ, नाम एवं रूपेण अपत्यत्वेन उचितं पौत्रप्रभृति एवं रूपेण यः अर्थः उक्तः सः अर्थः सिद्ध्यति इति कारणेन किमनेन अत्र अपत्यग्रहणेन, अपत्यं पौत्रप्रभृति इति सूत्रे अपत्यग्रहणेन किं प्रयोजनम्? अपत्याधिकारे एव सूत्रमस्ति खलु। तत्र गोत्रयुवसंज्ञाकरणसामर्थ्यात् गोत्रापत्यं युवापत्यम् इति तत्र लभ्यते एव। तर्हि अत्रापि अ, अपत्यं पौत्रप्रभृति इति यदुक्तम्, अपत्यग्रहणेन विनापि अपत्याधिकारे विद्यमानत्वात् तत्र सः अर्थः सिद्ध्यति, उक्तार्थः सिद्ध्यति इति चेत् अत्राहुः। किमाहुः इति चेत्, इदानीं तत्र सूत्रक्रमः कथमस्ति इत्युक्ते तस्यापत्यमिति तत्र आदौ अस्ति। तस्यापत्यम् इति सूत्रस्य संख्या 41, तस्यापत्यं 4192, तस्यापत्यमिति 4192 सूत्रसंख्या। एवमेव अपत्यं पौत्रप्रभृतिगोत्रमिति 41162 अग्रे वर्तते। जीवति तु वंश्ये युवा इति 163, 41163। तर्हि तस्यापत्यम् इत्यस्य अपत्यं पौत्रप्रभृतिगोत्रम् इत्यस्य च मध्ये इतोपि बहूनि सूत्राणि सन्ति। अत्र अस्मिन् विषये उच्यते, इदानीम् अपत्यग्रहणस्य किं प्रयोजनम् इति पृष्टम्। यतोहि तस्यापत्यमित्यधिकारे एव गोत्रयुवसंज्ञेऽपि वर्तेते, गोत्रसंज्ञापि अस्ति युवसंज्ञापि अस्ति। अतः तत्सामर्थ्यात् तत्र अपत्यमिति अर्थः सिद्ध्यति। किन्तु गोत्रापत्यमिति उच्यते, तस्य युवापत्यमिति उच्यते, अतः अपत्यार्थः सिद्ध्यति। अनेन अपत्यग्रहणेन किं प्रयोजनम् इति पृष्टम्। इदानीम् उच्यते, एकम् उदाहरणं दर्शयति। ते तद्राजाः इत्यत्र तच्छब्देन किं स्वीकरणीयम्? ते तद्राजाः, तद्राजसंज्ञाः भवन्ति। ते, ते इत्युक्ते के? ते तद्राजाः इत्यत्र तच्छब्देन जनपदशब्दात् क्षत्रियादन् इत्यादिना विहिताः ये अनादयः ते तद्राजाः भवन्ति, तद्राजसंज्ञायुक्ताः भवन्ति इति उक्तम्। न तु ततः प्राक्तनप्रत्ययाः, यतोहि ते इति पदेन ते प्रागुक्ताः सर्वेपि स्वीकर्तुं शक्येरन् कदाचित्। यतोहि तत्पदेन बुद्धिस्तपरामर्शकत्वात् कोऽपि अर्थः स्वीकर्तुं शक्यते। अतः
तच्छब्देन जनपदशब्दात् क्षत्रियादन् इत्यादिना ये विहिताः अनादयः ते एव गृह्येरन् इति कथम्? ततः प्राक्तनप्रत्ययाः अपि ग्रहीतुं शक्यन्ते खलु इति चेत् तत्र किमुक्तम् इत्युक्ते ते तद्राजाः इति तच्छब्देन गो जनपदशब्दात् क्षेत्र्यादन् इत्यादिभिः सूत्रैः ये अनादयः विहिताः ते एव स्वीक्रियन्ते न तु ततः प्राक्तनप्रत्ययाः। किमर्थम् इति चेत् गोत्रयुवसंज्ञाकाण्डेन विच्छिन्नत्वात्। तत्र गोत्र प्रसङ्गः युवप्रसङ्गश्च युवसंज्ञाप्रसङ्गश्च मध्ये आगतः तेन विच्छिन्नत्वात् तत्पदेन एते एव स्वीकरणीयाः। जनपदशब्दात् क्षत्रियादन्नित्यारभ्ये प्रत्ययाः ते एव स्वीकरणीयाः यतोहि ततः प्राक्तनाः स्वीकर्तुं न शक्यन्ते यतोहि तत्र पुनः गोत्रसंज्ञा युवसंज्ञादिकम् आगतं मध्ये। तद्वत् अत्रापि तथा च अपत्याधिकारपठनसामर्थ्यस्य उपक्षयात् इदानीं तस्यापत्यमिति अधिकारसूत्रं कुत्र अस्ति? 4192 पूर्वमस्ति। इदानीम् अपत्यं पौत्रप्रभृति इति कुत्र अस्ति? 41162 नाम कियत् अन्तरमस्ति, गेप् कियद् वर्तते। अतः अपत्याधिकारपठनसामर्थ्यस्य अपत्याधिकारपठनसामर्थ्यात् एवं रूपेण सामर्थ्यं वक्तुं न शक्यते। सामर्थ्यस्य उपक्षयात् सामर्थ्यस्य अप्राबल्यात् अपत्यस्य असम्बन्धशङ्का निराकरणाय नाम बहु पूर्वम् अपत्यमिति अस्ति खलु। अत्र इदानीम् अपत्यं पौत्रप्रभृति नाम अपत्यमिति नास्ति चेत् पौत्रप्रभृति इति भवति तर्हि तस्यापत्यम् इति अधिकारः अस्ति खलु इति चेत् तादृश तत्र अधिकारपठनसामर्थ्यस्य उपक्षयात् नाम तादृशं तस्य सामर्थ्यस्य प्राबल्यं नास्ति इति कारणेन तर्हि अपत्यस्य अत्र सम्बन्धः अस्ति वा न वा? नाम पौत्रप्रभृति इत्यत्र अपत्यत्वेन विवक्षितम् एवं रूपेण सः अर्थः भवति वा न वा, सम्बन्धः भवति वा न वा इति शङ्कानिराकरणाय पुनः अपत्यग्रहणम् अस्मिन् सूत्रे उक्तम् इति। तेन किं भवति इत्युक्ते पुनः दृढं भवति अपत्यत्वेन विवक्षितम् अपत्यत्वेन यः तत्र गोत्रादिः वर्तते नाम पौत्रादिः वर्तते तस्य गोत्रसंज्ञा भवति इति स्पष्टं भवति। पौत्रप्रभृति इति किम्? अनन्तरापत्ये माभूत्। पौत्रप्रभृति इति किमर्थमुक्तम् इति चेत् उपगोः अनन्तरापत्यम् अथवा गर्गस्य अनन्तरापत्यम् एवं रूपेण अनन्तरापत्ये अर्थे अनन्तरापत्यं नाम तस्य साक्षात् पुत्रः तत् अपत्यम्। गोत्रापत्यम् इत्युक्ते तस्य पौत्रः, युवापत्यम् इत्युक्ते तस्य प्रपौत्रः। एवं रूपेण अनन्तरापत्यं गोत्रापत्यं युवापत्यम् एवं रूपेण तत्र अपत्यम् अपत्यत्वेन विवक्षितमस्ति। परन्तु पौत्रप्रभृति इति न वदामश्चेत् यः पुत्रः अस्ति तस्यापि गोत्रसंज्ञा स्यात्। भवतु गोत्रसंज्ञा, कः क्लेशः इति चेत् तत्र कौञ्जिः गार्गिः इति तत्र अनन्तरापत्ये पौत्रप्रभृति इति नास्ति चेत् अनन्तरापत्येपि गोत्रसंज्ञा स्यात्। गोत्रसंज्ञायां गर्गादिभ्यो इन् इति यदस्ति गर्गस्य अनन्तरापत्यमित्यर्थेपि तत्र यन् प्रत्ययः स्यात्। तर्हि गार्गिः कौञ्जिः एवं रूपेण रूपाणि न स्युः। अतः किमुक्तं पौत्रप्रभृति एव गोत्रं भवति तत्रैव यन् प्रत्ययः। अतः गार्ग्यः गर्गस्य गोत्रापत्यं पुमान् गार्ग्यः इति भवति। तर्हि गर्गस्य पुत्रः इत्यर्थे किं भवति? गर्गस्य अनन्तरापत्यम् इत्यर्थे किं भवति इत्युक्ते तत्र तु गोत्रार्थः नास्ति यतोहि पौत्रप्रभृति इति कथनेन पुत्रस्य गोत्रसंज्ञा नास्ति। तेन किं प्रयोजनम् इति चेत् तत्र तु अत इन् इति सूत्रेण इन् प्रत्ययो भवति अनन्तरापत्यार्थे न तु यञ् इत्यर्थः। अत इन् इत्यत्रापि तस्यापत्यम् इति सूत्रानन्तरमस्ति इति कारणेन तत्रापि अपत्यसामान्यमेव अर्थः।
तत्र अनन्तरापत्यमपि स्वीकर्तुं शक्यते, पौत्रापत्यमपि स्वीकर्तुं शक्यते, युवापत्यमपि स्वीकर्तुं शक्यते इति तात्पर्यम्। अतः कुञ्जस्य अपत्यं कौञ्जिः, गर्गस्य अपत्यं गार्गिः इति तत्र अतैन् इति सूत्रेण इञ् प्रत्ययः भवति। नो चेत् अत्रापि गर्गादिभ्यो इन् इति यञ् प्रत्यये पुनः तत्र गार्ग्यः एवं रूपेण अनिष्टं स्यात्। अतः पौत्रप्रभृति इत्यस्य प्रयोजनम् उक्तम्। एतत्तु बालमनोरमायामपि चर्चितमस्ति। न चैवम् अपि अङ्गिरसः पौत्रे गर्गस्य अनन्तरापत्ये अतिप्रसङ्गः इति वाच्यम्। नाम अङ्गिरसः पौत्रः अस्ति, गर्गस्य पुत्रः अस्ति, तर्हि तत्र गोत्रसंज्ञा भवति वा? अङ्गिरसः महर्षेः यः पौत्रः अस्ति, गर्गस्य यः पुत्रः अस्ति, तस्य गोत्रसंज्ञा भवति वा इति चेत् नास्ति। किमर्थं? यस्य पौत्रादि, यस्य पौत्रः वर्तते तं प्रत्येव गोत्रसंज्ञा भवति, न तु अन्यं प्रति इति स्वीकारात्। एवञ्च गार्ग्यं प्रति अनन्तरापत्यत्वेन विवक्षायामपि एवञ्च गार्ग्यं प्रति अनन्तरापत्यत्वेन विवक्षायामपि गार्ग्यं प्रति अनन्तरापत्यः कः इत्युक्ते गर्गस्य पौत्रः भवति। तर्हि गर्गं प्रति तत् गोत्रत्वं निष्प्रत्यूहम्, नाम अवश्यं भवत्येव। तेन गर्गस्य गोत्रापत्यम् इत्यर्थे यञ् प्रत्ययः अवश्यं भवत्येव। अतः नाम यः यः गार्गिः अस्ति, नाम गर्गस्य पुत्रः, गर्गस्य अनन्तरापत्यम्, तत्र तस्य नाम गार्ग्यं प्रति अनन्तरापत्यत्वेन विवक्षायामपि, अनन्तरापत्यं कः इत्युक्ते गार्गेः पुत्रः, गार्गेः पुत्रः कः भवति? गर्गस्य पौत्रः भवति। अतः गर्गस्य पौत्रत्वेन यः वर्तते सः अपि अपत्यमेव। तर्हि तस्य गर्गस्य यः पौत्रः अस्ति, अपत्यं पौत्रप्रभृतिगोत्रम् इत्यनेन गोत्रत्वम् अवश्यं भवति। परन्तु यः गर्गस्य पुत्रः, यः अङ्गिरसः पौत्रः, तस्य तावत् गोत्रसंज्ञा न भवति। यतोहि यस्य पौत्रादि तं प्रत्येव गोत्रसंज्ञा इति स्वीकारात्। अतः गार्ग्यं प्रति, नाम गार्गेः यः पुत्रः अस्ति, साक्षात् पुत्रः, सः गर्गस्य गोत्रं भवितुमर्हति, गर्गस्य गोत्रापत्यं भवितुमर्हति। तदा तावत् गर्गादिभ्यो यञ् इति यञ् प्रत्ययो भवति। अतः गर्गस्य अपत्यं गार्गिः, गर्गस्य गोत्रापत्यं गार्ग्यः, गर्गस्य युवापत्यं गार्ग्यायण, एवं रूपेण तत्र अग्रे रूपाणि भवन्ति इति दिक्। एवञ्च तत्र बालमनोरमा तत्त्वबोधिनी च एवं रूपेण वर्तते। अवगतम्? कुत्रापि सन्देहः अस्ति वा? महोदय, एकः प्रश्नः। हम्म अत्र तद्राजा इत्यत्र यथा दृष्टान्तमुक्तं हम्म तद्वत् तस्यापत्यम् इत्यत्र केन सूत्रेण विच्छिन्नं भवति इति? तदेव तस्यापत्यम् इत्यनन्तरं बहूनि सूत्राणि सन्ति अन्यानि। 92 तस्यापत्यम् इत्यधिकारे एतत् सर्वम् आगच्छति। नाम गोत्रसंज्ञासूत्राणि, गोत्र प्रत्ययात् उच्यमानानि कार्याणि, एवं युव संज्ञावाचकात् उच्यमानानि कार्याणि सर्वाणि अपि सन्ति। तत् कदा आगच्छति, गोत्रं कदा आगच्छति इत्युक्ते 162 तावत्पर्यन्तम् अन्यानि सूत्राणि सन्ति। तर्हि तस्य च अस्य च कः सम्बन्धः इति प्रश्नः भवितुमर्हति खलु। यतोहि तावत् दूरमस्ति इति कारणेन तत्र अपत्याधिकारपठनसामर्थ्यम् इति वक्तुं न शक्यते। तत्सामर्थ्यात् इति तावत् दूरे वक्तुं न शक्यते। एकं सूत्रं पूर्वम् अथवा सूत्रद्वयपूर्वं चेत् कदाचित् वक्तुं शक्यते, अपत्याधिकारपठनसामर्थ्यात् इति वक्तुं शक्यते।
अतः सामर्थ्यं तावत् तावत् दूरं न भवति, तावत् दूरं तस्य अधिकारस्य पठनसामर्थ्यम् इति वक्तुं न शक्यते। अतः संशयो भवति तत्र अपत्यस्य तत्र गोत्रेण सह सम्बन्धः अस्ति वा न वा, अपत्यस्य यूना सह सम्बन्धः अस्ति वा न वा, एवं रूपेण सन्देहः भवितुमर्हति। तस्य सन्देहस्य निराकरणाय पुनः अत्र अपत्यग्रहणम् उक्तम्। तद् अपत्यग्रहणेन तत्र स्पष्टार्थो भवति अपत्यत्वेन विवक्षितम् इति। तदेव उक्तं खलु, नो चेत् तस्यापत्यमिति अधिकारादेव सिद्धे पुनः अपत्यग्रहणं किमर्थम् इति चेत् अपत्यत्वेन विवक्षितम् इति तत्र अर्थं बोधयितुं। तदेव किञ्चित् भिन्नरूपेण अत्र उच्यते उदाहरणद्वारा। तत्रापि तथैव खलु, ते तद्राजाः इत्यत्र ते के इत्युक्ते ते नाम पूर्वोक्ताः सर्वेपि स्वीकर्तुं शक्यन्ते। सर्वेपि स्वीकर्तुं शक्यन्ते चेत् सर्वेषामपि तद्राजसंज्ञा स्यात्, तद् न भवेत्। तदर्थं किमुक्तं, यत्र गोत्रयुवादिकं समाप्तं ततः अग्रे स्वीकरणीयम्, ततः पूर्वमपि प्रत्ययाः सन्ति, ते स्वीकर्तुं न शक्यन्ते। किमर्थम् इत्युक्ते तत्र गोत्रयुव काण्डेन तत्र अनादीनां विच्छिन्नत्वात्। अतः जनपदशब्दात् क्षत्रियादन्नित्यारभ्य ये तत्र अन्यान्नित्यादयः सन्ति तेषामेव ग्रहणं कर्तव्यं। कुत्र? तद्राजसंज्ञायां, न तु तस्मात् पूर्वं विद्यमानाः अन्ये प्रत्ययाः। तद्वत् अत्रापि बहूनि सूत्राणि मध्ये पठितानि। अतः तैः विच्छिन्नत्वात् तर्हि अपत्यस्य अत्र गोत्रसंज्ञा सह सम्बन्धः अस्ति वा इति शङ्का भवेत्, तन्निवारणाय इति कथ्यते। वस्तुतः तत्र मण्डूकप्लुत्यधिकारः अस्ति, एवम् अधिकारस्य भिन्नभिन्नप्रकाराः सन्ति, तेन वक्तुं शक्यते। तथापि सामान्यरूपेण अधिकारसामर्थ्यात् अत्र अपत्यार्थः सिद्ध्यति, पुनः अपत्यग्रहणं किमर्थं व्यर्थं खलु इति सामर्थ्यं वक्तुं न शक्यते, यतोहि तत्र मध्येपि कानिचन सूत्राणि सन्ति। अतः तदनन्तरं गोत्रमस्ति इति कारणेन तस्य अपत्यस्य अस्य गोत्रस्य च कः सम्बन्धः इति कदाचित् सन्देहः भवितुं शक्येत। तन्निवारणार्थं पुनः अपत्यग्रहणम् उक्तम् इति कारणेन स्पष्टता भवति इति तात्पर्यम्। अतः अपत्यत्वेन यद्विवक्षितं पौत्रप्रभृति इति अस्य अर्थः क्रियते। महोदय, अत्र अनुवृत्ति अस्ति चेत् मण्डूकप्लुति वा नो चेत् सूत्रद्वयेन अनुवृत्ति भवति चेत् अवगम्यते, परन्तु अत्र अधिकारः अपि तादृशमेव विच्छिन्नं भवति वा? हा, इत्युक्ते अधिकारसामर्थ्यम् इति, अधिकारसामर्थ्यमिति वक्तुं न शक्यते इति। अधिकारः अस्त्येव, तस्यापत्यमिति अधिकारः अस्त्येव, परन्तु अधिकारसामर्थ्यात् अत्र पुनः अपत्यग्रहणं व्यर्थं खलु इति सामर्थ्यमादाय वक्तुं न शक्यते। सामर्थ्यस्य उपक्षयः इति उच्यते। उपक्षयः नाम तत्र ह्रासः, सामर्थ्यस्य प्राबल्यं नास्ति। अपत्याधिकारपठनसामर्थ्यात् इति सामर्थ्यं वक्तुं न शक्यते। तस्यापत्यमिति अधिकारे एव अस्ति वस्तुतः। अतः अधिकारसामर्थ्यमादाय, उदाहरणार्थम् इदानीं कस्यचित् गृहे कश्चित् नेता भवति, तस्य पुत्रः किमपि अनिष्टं कार्यं करोति, तर्हि सः वदति मम पिता नेता वर्तते, अतः तत्सामर्थ्यात् अहं किमपि करोमि, कर्तुं शक्नोमि, मम कोऽपि नियन्त्रकः नास्ति इति वदति चेत् कथं न चलति। तद्वत् अत्र इति तथा नाम सामर्थ्यं वक्तुं न शक्यते इति। यद्यपि सः किमपि कर्तुं शक्नोति, नेता अस्ति, सः तादृशं कुर्वन्ति, तादृशं न भवेदिति तादृश शङ्कानिवारणाय एव पुनः अपत्यग्रहणं कृतम्। पुनश्च महोदय, अत्र अपत्यम् इति शब्दस्य अवच्छेदकविषये भवान् उक्तवान्, तद् सम्यक् न अवगतम्। अपत्यस्य शब्दस्य हा, अवच्छेदक
पौत्रत्वादिकं शक्यतावच्छेदकं नास्ति, अपि तु अपत्यत्वमेव शक्यतावच्छेदकम्। नाम अण् प्रत्ययस्य कः अर्थः, शक्यार्थः कः? औपगवः इत्यत्र उपगोः गोत्रापत्यम् औपगवः इति उच्यते। उपगुशब्दात् तस्यापत्यमिति सूत्रेण अण् प्रत्ययः कृतः। अण् प्रत्ययस्य शक्यार्थः कः? पौत्रः इति वा अथवा अपत्यमिति वा इति प्रश्नः तावदेव। पौत्र अण् अपत्यम् इत्यत्र वा? हा तदेव नाम उपगोः गोत्रापत्यम् इत्यत्र इत्यत्र अत्र शब्दद्वये अत्र व्याख्यानमस्ति वा? गोत्रं वा अपत्यं वा इति? सत्यं सत्यं न न अस्तु। गोत्रमिति न पौत्रं पौत्रः गोत्रम् इत्युक्ते कः? पौत्रः खलु, पौत्रप्रभृति इति उक्तं। एवम् एवम्। तर्हि उपगोः यः पौत्रः अस्ति सः पौत्रत्वेन विवक्ष्यते वा अपत्यत्वेन वा? कथं विवक्ष्यते? गोपगोः पौत्रः अपि अ, उपगोः पौत्रः अपि औपगवः एव किल? सत्यं, परन्तु सः पौत्रत्वेन विवक्ष्यते वा अपत्यत्वेन विवक्ष्यते वा? अपत्यमेव किल? तदेव उक्तम्, अपत्यत्वेन विवक्ष्यते न तु पौत्रत्वेन। यद्यपि सः पौत्र एव, यतोहि तृतीयापत्यमस्ति, अतः सः पौत्रः एव, परन्तु पौत्रत्वेन विवक्षा न क्रियते, अपि तु अपत्यत्वेन एव। यतोहि अपत्यम् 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 इति सर्वत्र समानं खलु, सन्ततिः सन्तानं समानं। सत्यम्। 1 2 3 4, 1 इति मूलपुरुषः, सेकेण्ड् इति तस्य पुत्रः, थर्ड जनरेशन इति पौत्रः, पुनश्च फोर्थ जनरेशन थर्ड जनरेशन इत्युक्ते गोत्रं, फोर्थ जनरेशन युवा। इत्युक्ते अग्रे युवा इति उच्यते। एवं रूपेण फस्ट् सेकेण्ड् थर्ड फोर्थ एवमस्ति क्रमः। तत्र फस्ट् तु मूलपुरुषः, सेकेण्ड् द्वितीयः यः अस्ति सः तस्य पुत्रः, तृतीयः यः अस्ति सः पौत्रः, वस्तुतः पौत्रः, परन्तु वयं पौत्रत्वेन न विवक्षामः, वक्तुं न इच्छामः। किं वक्तुम् इच्छामः? अपत्यत्वेन, सन्तानत्वेन। अपत्यं नाम अत्र भ्रमः न स्यात्, अपत्यं नाम पुत्रः इत्यपि अर्थे वर्तते प्रयोगः, परन्तु अत्र अपत्यं नाम सन्ततिः, सन्ततित्वेन विवक्षा करणीया, न तु पौत्रत्वेन। तस्मिन् विषये एव पूर्वमुक्तम्। एवं स्पष्टं महोदय। अपत्यत्वेनैव विवक्षा करणीया। अपत्यं कीदृशम् इति चेत् गोत्रापत्यम् इत्यर्थः, अपत्यं कीदृशम् इति चेत् युवापत्यम् इत्यर्थः, अपत्यं कीदृशम् इत्युक्ते अनन्तरापत्यम् इत्यर्थः। एवं रूपेण तस्य अनन्तरापत्यं विशेष युवापत्यमिति तस्य विशेषणमेव भवति इति। तस्य विशेषणं भवितुमर्हति, तदा ज्ञायते, एवं स्पष्टतया भवति, ज्ञायते। अत एव एवं। विग्रहवाक्ये वयं गर्गस्य गोत्रापत्यम् इति वदामः। नो चेत् गर्गस्य अपत्यम् इत्यर्थः पर्याप्तः, परन्तु न ज्ञायते खलु अत्र अनन्तरापत्यम् इत्यर्थे सः इच्छति वा, गोत्रापत्यम् इत्यर्थे इच्छति वा, अथवा युवापत्यम् इत्यर्थे इच्छति वा इति न ज्ञायते। अतः स्पष्टतार्थं गर्गस्य गोत्रापत्यं, गर्गस्य अनन्तरापत्यं, गर्गस्य युवापत्यम्, एवं रूपेण गोत्र युवा अनन्तर एवं रूपेण विशेषणं योजयामः स्पष्टतार्थं। यद्यपि अपत्यमिति पर्याप्तं, यतोहि सूत्रं तु तस्यापत्यम् इत्येव। तत्र तस्य अनन्तरापत्यं, तस्य गोत्रापत्यं, तस्य युवापत्यम् इति सूत्रं नास्ति, परन्तु अपत्यम् इत्युक्ते सर्वापत्यम् इत्यर्थः। तेन रूपाणि भिन्नानि भवन्ति। अनन्तरापत्यम् इत्युक्ते इति वदति चेत् गार्गिः इति रूपं भवति, गोत्रापत्यम् इति वदति चेत् गर्गादिभ्यो यन् इति यन् प्रत्ययो भवति, गार्ग्यः इति रूपं भवति। यदि गर्गस्य युवापत्यम् इति वदति चेत् गार्ग्यायणः इति तत्र फक् प्रत्ययो भवति। एवं रूपेण अत्र अनन्तरापत्यरूपभेदः, गोत्रापत्यरूपभेदः, युवापत्यरूपभेदः अस्ति, परन्तु सर्वत्र किमस्ति सामान्येन अपत्यमिति अस्ति। अतः गोत्रं कदा भवति इत्युक्ते यत् तृतीयापत्यमस्ति, नाम पौत्रप्रभृति। तृतीयम् इत्युक्ते किम् इति चेत् पौत्रः इति एव खलु वक्तव्यम्। अतः पौत्रप्रभृति यदस्ति तस्यैव तत्र गोत्रसंज्ञा भवति। हम्म एवम् आचार्य अवगतम्। एवं रूपेण। ओके।
अस्तु तर्हि श्वः पठामः। अतः धन्यवादः महोदय। रूपेण किञ्चित् गभीरविचाराः सन्ति, अतः सूत्रं किञ्चित् अल्पमेव भवति, एकैकं सूत्रमेव भवति। शीघ्रं गच्छामि चेत् पुनः तत्र कस्य कुत्र अन्वयः, अपत्यम् इत्युक्ते किम् इति, तत्र कस्य कुत्र अन्वयः इति संशयो भवेत्। किञ्चित् तत्र प्रौढग्रन्थानामपि तत्र व्याख्यानं वर्तते, अतः झटिति नावगम्येत। अतः किञ्चित् आरम्भकाले इदानीम् एकैकमेव सूत्रं भवेत्। एतत् अपत्यप्रकरणं किञ्चित् अग्रे गच्छति चेत् पुनः तावान् क्लेशो नास्ति। अग्रे काचित् कारिका अपि अस्ति, नाम जीवति दोषे वा इति। युवप्रकरणेपि किञ्चित् तत्र विचाराः, केचन विचाराः सन्ति, तदनन्तरं सुलभं भवति। ओके, श्वः मिलामः। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम्। शारदा